श्रीगुरुदेवदत्त अथ श्रीदत्तमालामन्त्र ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्तात्मने बालोन्मत्तपिशाच वेषाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आम असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौं असाध्याकर्षणाय एम वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौ सर्वमनक्षोभणाय श्रीं महासम्पत्प्रदाय क्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वशट वशिकुरु वशिकुरु वौषट् आकर्षय आकर्षय हुं विद्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठ ठ स्तम्भय स्तम्भय खें खें मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्दि छिन्दि ग्रहान्निवारय निवारय व्याधिन् विनाशय विनाशय दुःखं हर हर दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाच वेषाय महायोगिने अवधूताय अनसुआनंदवर्धनाय अत्रिपुत्रा ओम भवबंध विमोचनाय आं असाध्यसाधनायं सर्विभूतिदा क्रौ असाध्याकर्षण वग्रदा क्लीं जगत्रशीक सौ श्रीम महासंपत्प्रदा क्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वशट वशिकुरु वशिकुरु वौषट आकर्षय आकर्षय हुं विद्वेषय विद्वेषय फट उच्चाटय उच्चाटय ठ ठ स्तम्भय स्तम्भय खें खें मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परमन्त्रपरयन्त्रपरतन्त्राणि छिन्दि छिन्दि ग्रहान् निवारय निवारय व्याधिन् विनाशय विनाशय दुःखं हर हर दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्तात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अनस्यानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आं असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौं असाध्याकर्षणाय एम वाग्प्रदाय क्लीं जगत्रयवशीकरणाय सौ सर्वमनक्षोभणाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वषट् वशिकुरु वशीकुरु वौषट् आकर्षय आकर्षय हुं विद्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठ ठ स्तम्भय स्तम्भय खें खें मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्रपरयन्त्र परतन्त्राणि छिन्दि छिन्दि निवारय निवारय व्याधिन् विनाशय विनाशय दुःखं हर हर दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्तात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अनस्यानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आं असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौं असाध्याकर्षणाय ऐं वाग्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनक्षोभणाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वषट् वशीकुरु वशीकुरु वौषट आकर्षय आकर्षय हुं विद्वेषय विद्वेषय फट उच्चाटय उच्चाटय ठट ठ स्तम्भय स्तम्भय खें खें मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्दि छिन्दि निवारय निवारय व्याधिन् विनाशय विनाशय दुःखं हर हर दारिद्र्यं विद्रामय विद्रामय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरण मात्र महायोगिने महाभयनिवार चिदान्दत्मने बाोन्मत्शाचवेशा वर्धनाय अत्रिपुत्राय ओम भवबंध विमोचनाय आम असाध्य साधनाय ह्रीं सर्वविभूतिदाय क्रौं असाध्याकर्षणाय ऐं वाग्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौ सर्वमनुक्षोभनाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वषट् वशिकुरु वशिकुरु वौषट् आकर्षय आकर्षय विद्वेषय फट उच्चाटय उच्चाटय ठ स्तंभय स्तंभय खेम खेम मारय मारय नम संपन्नय संपन्नय स्वाहा पोषय पोषय परमंत्र परतंत्रा छिंदी निवारय निवारय निवारनाशय विनाशय दुखम हर हर दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अनस्यानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आं असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौं असाध्याकर्षणाय ऐं वाग्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनक्षोभणाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वशट वशीकुरु वशीकुरु वौषट आकर्षय आकर्षय विद्वेषय विद्वेषय फट उच्चाटय उच्चाटय ठ स्तंभय स्तंभय खेम खेम मारय मारय नम संपन्नय संपन्नय स्वाहा पोषय पोषय परमंत्र परतंत्रण चिंदी छिंदी ग्रहाय निवारय निवारय व्याधिन विनाशय विनाशय दुखम हर हर दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्तात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आं असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रौं असाध्याकर्षणाय एं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौ सर्वमनुक्षोभणाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वशट वशिकुरु वशिकुरु वौषट आकर्षय आकर्षय हुं विद्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठट् ठ स्तम्भय स्तम्भय खें खें मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्दि छिन्दि ग्रहान्निवारय निवारय व्याधिन् विनाशय विनाशय दुःखं हर हर दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानदा चिदान्तात्मने बाोन्मत्शाचवेशा महायोगिनेवधूतायसूयानंदवर्धनाय अत्रिपुत्राय ओम भवबंध विमोचनाय आम असाध्य साधनाय रीम सर्वविभूतिदाय क्रौं असाध्याकर्षणाय ऐं वाग्प्रदाय क्लीं जगत्त्रयवशीकरणाय सौः सर्वमनुक्षोभणाय श्रीं महासम्पत्प्रदाय ग्लौं भूमण्डलाधिपत्यप्रदाय द्रां चिरञ्जीविने वशट वशीकुरु वशीकुरु वौषट आकर्षय आकर्षय हुं विद्वेषय विद्वेषय फट् उच्चाटय उच्चाटय ठ ठ स्तम्भय स्तम्भय खें खें मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्दि छिन्दि ग्रहान्निवारय निवारय निवारय व्याधिन्विनाशय विनाशय दुःखं हर हर दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय चिच्चितं तोषयतोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने वेशाय महायोगिने अवधूताय अनसूयानन्दवर्धनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आं असाध्यसाधनाय ह्रीं सर्वविभूतिदाय क्रों असाध्याकर्षणाय ऐं वाक्प्रदाय क्लीं जगत्रयशीक सौ सर्वनश्शोभनाय महासंपत्दा ग्लौ भूमंडलाधिपत्यप्रदा द्राम चिरंजीवीने वशट वशीकु वशीकु वौषट वशी आकर्षय आकर्षय हुम विद्वेशय विदेशय फट उच्चाटय उच्चाटय ठ स्तंभय स्तंभय खें खें मारय मारय नमः सम्पन्नय सम्पन्नय स्वाहा पोषय पोषय परमन्त्र परयन्त्र परतन्त्राणि छिन्दि छिन्दि ग्रहान्निवारय निवारय व्याधिन् विनाशय दुःखं हर हर दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाच वेषाय महायोगिनेवधूताय अनसूयानंदवर्धनाय अत्रिपुत्राय ओम भवबंध विमोचनाय आम असाध्य साधनाय ह्री क्रोम क्रौ एम वग्प्रदा क्लीम जगत्रशीकरणा सौ सर्वनक्षोभनाय श्री महासंपत्दा ग्लौ भूमंडलाधिपत्यप्रदा द्रा चिंजी वशट वश वशिकुरु वौषट आकर्षय आकर्षय हुम विद्वेशय विदेशय फट उच्चाटय उच्चाटय ठ स्तंभय स्तंभय खेम खेम मारय मारय नम संपन्नय संपन्नय स्वाहा पोषय पोषय परयन्त्र परतन्त्राणि छिन्दि छिन्दि ग्रहान् निवारय निवारय व्याधिन् विनाशय विनाशय दुःखं हर हर दारिद्र्यं विद्रावय विद्रावय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने बालोन्मत्तपिशाचवेषाय महायोगिने अवधूताय अत्रिपुत्राय ओम भवबंध विमोचनाय आम असाध्य साधनाय असाध्यसाधनायं सर्विभूतिदा क्रौ असाध्याकर्षण ऐं वग्रदा क्ली जगत्रशीकरणा सौ श्रीम महासंपत्प्रदा क्लौ भूमंडलाधिपत्यप्रदा द्राम चिरंजीवीने वशट वशिकुरु वशिकुरु वोषट आकर्षय आकर्षय हुम विद्वेशय विद्वेशय फट उच्चाटय उच्चाटय ठ स्तंभय स्तंभय खेम खेम मारय मारय नमः संपन्नय संपन्नय स्वाहा पोषय पोषय परमन्त्रपरयन्त्र परतन्त्राणि छिन्दि छिन्दि ग्रहान् निवारय निवारय व्याधिन् विनाशय विनाशय दुःखं हर हर दारिद्र्यं विद्रामय विद्रामय देहं पोषय पोषय चित्तं तोषय तोषय सर्वमन्त्रस्वरूपाय सर्वयन्त्रस्वरूपाय सर्वतन्त्रस्वरूपाय सर्वपल्लवस्वरूपाय ॐ नमो महासिद्धाय स्वाहा